एकषष्टं संभाषणं मातुलाह आगमिष्यति अंबा अंबा मातुलाह नागपुरतः आगच्छति वत्सै मातुलस्य आगमनं कहसूचितवान् अंबा तातः उक्तवान् अद्य मातुलाह आगच्छति इति मातुलाह आगच्छति चेत् किमकिम करोति

पुनः कदापि तेन सह सम्भाषणम् न करोमि किमर्थम् पुत्री निरीक्षा वा पश्यतु बहिः सह कोऽपि सम्भाषणम् अम्ब मातुलः आगतवान् माम आगच्छतु मम क्रीडासाधनानि दर्शयामि कति वर्षाणि अभवन् किम् अस्माकम् स्मरणम् न भविष्यति වත්සේකිම් ඒකේන ශ්වාසයන ඒව සර්මම් වදති. ප්‍රථමම් මාතුලාය පානියම් දනාතු. අහෝ අධ්‍ය පූර්වදිෂි සූරෝදයහ ජාතහකින් සූරෝධයහ පූරෝදිශි ඒව දිවාාකරහතුූ භවතාම් පුරතහ උපස්थිතහ.